அதர்வ ரகசியத்தில் பார்கவ ரிஷி அருளிய ரகசியத்தில் ரகசியமான அற்புத பலன்களை அள்ளித்தரவல்ல ஸ்ரீ நாராயண ஹிருதயம் மற்றும் ஸ்ரீ லக்ஷ்மி ஹிருதயம் பாராயணம் செய்யலாம். இதை பாராயணம் செய்து மகா தரித்திரன் கூட பெரும் தனவானாகிறான். தொடர்ந்து இதை பாராயணம் செய்து வர கஷ்டங்கள் காணாமல் போகும், வறுமை அடியோடு ஒழியும், சந்தேகமில்லாமல் செல்வ செழிப்பும் மகிழ்ச்சியும் நிலைத்திருக்கும். இந்த தினத்தில் சொல்ல மடங்கு பலன் அதிகம். 2 ஸ்தோத்திரங்களையும் சேர்த்துதான் பாராயணம் செய்ய வேண்டும். இதை ஜபித்து வந்த முன்னோர்கள் சகல சௌபாகியங்களும் பெற்று தலைமுறை தலைமுறையாக ஸ்ரீ லக்ஷ்மி கட்டாட்சமும் நீண்ட ஆயுள், ஆரோக்கியம், அமைதியும் மகிழ்ச்சியும் பெற்று வாழ்ந்து வந்தன. தினமும் சொல்ல முடியாவிட்டாலும் வெள்ளிக்கிழமையிலும் முக்கிய நாட்களில் பண்டிகை தினங்களில் சொல்லி பலன் பன்மடங்கு பெற்றிடலாம். நாம ஸ்தோத்திரத்தை பார்க்கலாம். நாராயண ஹிருதய ஸ்தோத்திரம். அஸ்ய ஸ்ரீ நாராயண ஹிருதய ஸ்தோத்திர மந்திரஸ்ய பார்கவ ரிஷிஹி அனுஷ்டுப் சந்தஹ ஸ்ரீ லக்ஷ்மி நாராயணோ தேவதா ஓம் பீஜம் நம சக்திஹி நாராயணாயேதி கீலகம் ஸ்ரீ லக்ஷ்மி நாராயண பிரீத்யர்த்தே ஜபே விநியோகः. ध्यानम् उद्यादादित्य सङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्यायेल्लक्ष्मीपतिं हरिं त्रैलोक्याधारचक्रं तदुपरि कमठं तत्र चानन्दभोगी तन्मध्ये भूमिपद्माङ्कुशशिखरदलं कर्णिकाभूतमेरुं तत्रस्थं शान्तमूर्तिं मणिमयमकुटं कुण्डलोद्भासिताङ्गं लक्ष्मीनारायणाख्यं सरसिजनयनं सन्ततं चिन्तयामि। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो दाता नारायणः परः नारायणः परो दाता नारायण नमोऽस्तु ते। नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तु ते। नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोऽस्तु ते। नारायणाद् विधिर्जातो जातो नारायणाद् भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षान् नारायण नमोऽस्तु ते। नारायण उपास्य स्याद् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेव्यो नारायणः शुद्धो नारायण नमोऽस्तु ते। नारायणत्वमेवासि दहराज्ञे हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा धृत्वा जपामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्माया मोहितं विश्वं त्वयैव परिकल्पितं त्वदिष्टानमात्रेण सा वै सर्वार्थकारिणी त्वमेताञ्च पुरस्कृत्य सर्वकामान् प्रदर्शय न मे त्वदन्यस्रातास्ति त्वदन्यन्न हि दैवतं त्वदन्यन्न हि जानामि पालकं पुण्यवर्धनम् यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो। पापिनामहमेवाग्र्यो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये। त्वयाहं नैव सृष्टश्चेन्न स्यात् तव दयालुता आमयो वा न सृष्टश्चेदौषधस्य वृतोदयः पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृत् त्वदन्यः कोऽत्र पापेभ्यः स्रातास्ति जगतीतले। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव सेव्यश्च गुरुस्त्वमेव त्वमेव सर्वं मम देव देव। प्रार्थनादशकं चैव मूलाष्टकमतः परम्। यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेतद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुध्यति सर्वदा। एतत् सङ्कलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेद्यः सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयमादौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत्। पुनर्नारायणं जाप्यं सङ्कलीकरणं भवेत्। एवं मध्ये द्विवारेण जपेत् सङ्कलितं तु तत्। लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं तद्वज्जपादिकं कुर्यादेतत् सङ्कलितं शुभम्। सर्वान् कामानवाप्नोति आदिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान्न सर्वत्र प्रकाशयेत्। इति गुह्यतमं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत् साधये सुधीः। यत्रैतत्पुस्तकं तिष्ठेल्लक्ष्मीनारायणात्मकं भूतपैशाच वेतालभयं नैव तु सर्वदा। लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः। भृगुवारे च रात्रौ च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः। गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः। इति अथर्वरहस्ये उत्तरभागे नारायणहृदयं सम्पूर्णम्। श्री लक्ष्मीहृदय स्तोत्रम्। अस्य श्री महालक्ष्मी हृदय स्तोत्र महामन्त्रस्य भार्गव ऋषिः अनुष्टुपादीनि नाना छन्दांसि आद्यादि श्री महालक्ष्मीर्देवता श्रीं बीजं ह्रीं शक्तिः ऐं कीलकम् आद्यादि महालक्ष्मी प्रसाद सिद्ध्यर्थं जपे विनियोगः। ध्यानम् हस्तद्वयेन कमले धारयन्तीं स्वलीलया हारनूपुरसंयुक्तां लक्ष्मीं देवीं विचिन्तये। कौशेयपीतवसनामरविन्दनेत्रां पद्मद्वयाभयवरोद्यत पद्महस्ताम् उद्यच्चतार्कसदृशीं परमाङ्कसंस्थां ध्यायेद्विदीशनतपादयुगां जनित्रीम्। पीतवस्त्रां सुवर्णाङ्गीं पद्महस्तद्वयान्वितां लक्ष्मीं ध्यात्वेति मन्त्रेण स भवेत् पृथिवीपतिः। मातुलुङ्गं गदां केटं पाणौ पात्रं च बिभ्रति नागं लिङ्गं च योनिं च बिभ्रतीं चैव मूर्धनि। वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बूनदाभां तेजोरूपां कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं ददानाम् आद्यां शक्तिं सकलजननीं विष्णुवामाङ्कसंस्थाम्। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं सर्वकामफलावाप्तिसाधनैकसुखावहं स्मरामि नित्यं देवेशि त्वया प्रेरितमानसः त्वदाज्ञां शिरसा धृत्वा भजामि परमेश्वरीम्। समस्तसम्पत्सुखदां महाश्रियं समस्तसौभाग्यकरीं महाश्रियं समस्तकल्याणकरीं महाश्रियं भजाम्यहं ज्ञानकरीं महाश्रियं विज्ञानसम्पत्सुखदां सनातनीं विचित्रवाग्भूतिकरीं मनोहराम् अनन्तसम्मोदसुखप्रदायिनीं नमाम्यहं भूतिकरीं हरिप्रियां समस्तभूतान्तरसंस्थितां त्वं समस्तभोक्त्रीश्वरि विश्वरूपे। तन्नास्ति यत्तवद्वयतिरिक्तवस्तु त्वत्पादपद्मं प्रणमाम्यहं श्री दारिद्र्यदुःखौगतमोपहन्त्री त्वत्पादपद्मं मयि सन्निधत्स्व। दीनार्तिविच्छेदनहेतुभूतैः कृपाकटाक्षैरभिषिञ्च मा श्री अम्ब प्रसीद करुणासुदयार्धदृष्ट्या। मां त्वत्कृपाद्रविणगेहमिमं कुरुष्व। आलोकय प्रणतहृद्गतशोकहन्त्रि त्वत्पादपद्मयुगलं प्रणमाम्यहं श्री। शान्त्यै नमोऽस्तु शरणागतरक्षणायै कान्त्यै नमोऽस्तु कमनीयगुणाश्रयायै क्षान्त्यै नमोऽस्तु दुरितक्षयकारणायै दात्रै नमोऽस्तु धनधान्यसमृद्धिदायै। शत्यै नमोऽस्तु शशिशेखरसंस्तुतायै रत्यै नमोऽस्तु रजनीकरसोदरायै भक्त्यै नमोऽस्तु भवसागरतारकायै मत्यै नमोऽस्तु मधुसूदनवल्लभायै लक्ष्म्यै नमोऽस्तु शुभलक्षणलक्षितायै सिद्ध्यै नमोऽस्तु शिवसिद्धसुपूजितायै धृत्यै नमोऽस्त्वमितदुर्गतिभञ्जनायै गत्यै नमोऽस्तु वरसद्गतिदायिकायै देव्यै नमोऽस्तु दिवि देवगणार्चितायै भूत्यै नमोऽस्तु भुवनार्तिविनाशनायै दात्रै नमोऽस्तु धरणीधरवल्लभायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। सुतीव्रदारिद्र्यविदुःखहन्त्रै नमोऽस्तु ते सर्वभयापहन्त्रै श्रीविष्णुवक्षस्थलसंस्थितायै नमो नमः सर्वविभूतितायै। जयतु जयतु लक्ष्मी लक्षणालङ्कृताङ्गी जयतु जयतु पद्मा पद्मसद्माभिवन्द्या जयतु जयतु विद्या विष्णुवामाङ्कसंस्था जयतु जयतु सम्यक् सर्वसम्पत्करी श्री। जयतु जयतु देवी देवसङ्गाभिपूज्या जयतु जयतु भद्रा भार्गवी भाग्यरूपा जयतु जयतु नित्या निर्मलज्ञानवेद्या जयतु जयतु सत्या सर्वभूतान्तरस्था जयतु जयतु रम्या रत्नगर्भान्तरस्था जयतु जयतु शुद्धा शुद्धजाम्बूणदाभा जयतु जयतु कान्ता कान्तिमद्भासिताङ्गी जयतु जयतु शान्ता शीघ्रमागच्छ सौम्ये। यस्याः कलायाः कमलोद्भवाद्या रुद्राश्च शक्रप्रमुखाश्च देवाः जीवन्ति सर्वेऽपि सशक्तयस्ते प्रभुत्वमाप्ताः परमायुषस्ते। लिलेखनिटिले विधिर्मम लिपिं विसृज्यान्तरं त्वया विलिखितव्यमेतदिति तत्फलप्राप्तये तदन्तरफले स्फुटं कमलवासिनी श्रीरिमां समर्पय समुद्रिकां सकलभाग्यसंसूचिकां। कलया ते यथा देवि जीवन्ति सचराचरा तथा सम्पत्करे लक्ष्मि सर्वदा सम्प्रसीद मे। यथा विष्णुर्ध्रुवे नित्यं स्वकलां सन्न्यवेशयत् तथैव स्वकलां लक्ष्मी मयि सम्यक् समर्पय। सर्वसौख्यप्रदे देवी भक्तानामभयप्रदे अचलां कुरु यत्नेन कलां मयि निवेशिताम्। मुदास्तां मत्पाले परमपदलक्ष्मी स्फुटकला सदा वैकुण्ठ श्रीर्निवसतु कला मे नयनयोः। वसेत् सत्ये लोके मम वचसि लक्ष्मीर्वरकला श्रियश्वेतद्वीपे निवसतु कला मे स्वकरयोः। तावन्नित्यं ममाङ्गेषु क्षीराब्धौ श्रीकला वसेत् सूर्याचन्द्रमसौ यावद्यावल्लक्ष्मीपतिश्रिया। सर्वमङ्गलसम्पूर्णा सर्वैश्वर्यसमन्विता आद्यादिश्रीर्महालक्ष्मी त्वत्कला मयि तिष्ठतु। अज्ञानतिमिरं हन्तुं शुद्धज्ञानप्रकाशिका सर्वैश्वर्यप्रदा मेस्तु त्वत्कला मयि संस्थिता। अलक्ष्मीं हरतु क्षिप्रं तमः सूर्यप्रभायता वितनोतु मम श्रेयस्त्वत्कला मयि संस्थिता। ऐश्वर्यमङ्गलोत्पत्ति त्वत्कलायां निधीयते मयि तस्मात् कृतार्थोऽस्मि पात्रमस्मि स्थितेस्तव। भवदावेशभाग्यार्हो भाग्यवानस्मि भार्गवी त्वत्प्रसादात् पवित्रोऽहं लोकमातर्नमोऽस्तु ते। पुनासि मां त्वत्कलयैव यस्मात् अतः समागच्छ ममाग्रतस्त्वं। परं पदं श्रीर्भव सुप्रसन्ना मय्यच्युतेन प्रविशादि लक्ष्मीः। श्रीवैकुण्ठस्थिते लक्ष्मी समागच्छ ममाग्रतः। नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोकस्थिते लक्ष्मि त्वं ममागच्छ सन्निधिं। वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपस्थिते लक्ष्मी शीघ्रमागच्छ सुव्रते। विष्णुना सहिते देवी जगन्मातुः प्रसीद मे। क्षीराम्बुधिस्थिते लक्ष्मी समागच्छ समाधवा। त्वत्कृपादृष्टिसुदया सततं मां विलोकय। रत्नगर्भस्थिते लक्ष्मी परिपूर्णे हिरण्मये। समागच्छ समागच्छ स्थित्वा सुपुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले। प्रसन्ने कमले देवी प्रसन्न हृदया भव। श्रीधरे श्रीमहाभूते त्वदन्तस्थं महानिधिं। शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुदे वसुदोग्री कृपामये। त्वत्कुक्षिगत सर्वस्वं शीघ्रं मे सम्प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे। त्वद्गर्भगत हेमादीन् सम्प्रदर्शय दर्शय। रसातलगते लक्ष्मी शीघ्रमागच्छ मे पुरः। न जाने परमं रूपं मातर्मे सम्प्रदर्शय। आविर्भव मनोवेगात् शीघ्रमागच्छ मे पुरः। मावत्सबैरिहेत्युक्त्वा कामं गौरिव रक्ष मां। देवि शीघ्रं समागच्छ धरणी गर्भसंस्थिते। मातस्त्वद्भृत्य भृत्योऽहं मृगये त्वां कुतूहलात्। उत्तिष्ठ जागृहि त्वं मे समुत्तिष्ठ सुजागृहि। अक्षयान् हेम कलशान् सुवर्णेन सुपूरितान्। निक्षेपान् मे समाकृष्य समुद्धृत्य ममाग्रतः। समुन्नतानना भूत्वा समादेहि धरान्तरात्। मत्सन्निधिं समागच्छ मदाहितकृपारसात्। प्रसीद श्रेयसां दोग्ध्री लक्ष्मीर्मे नयनाग्रतः। अत्रोपविश लक्ष्मि त्वं स्थिरा भव हिरण्मये। सुस्थिरा भव सम्प्रीत्या प्रसीद वरदा भव। आनीतांस्तु तथा देवी निधीन् मे सम्प्रदर्शय। अद्य क्षणेन सहसा दत्त्वा संरक्ष मां सदा। मयि तिष्ठ तथा नित्यं यतेन्द्रादिषु तिष्ठसि। अभयं कुरु मे देवी महालक्ष्मी नमोऽस्तु ते। समागच्छ महालक्ष्मी शुद्धजाम्बूनदप्रभे। प्रसीद पुरतस्थित्वा प्रणतं मां विलोकय। लक्ष्मीर्भुवं गता भासि यत्र यत्र हिरण्मयी। तत्र तत्र स्थिता त्वं मे तव रूपं प्रदर्शय। क्रीडन्ती बहुधा भूमौ परिपूर्णकृपामयी। मम मूर्धनि ते हस्तम् अविलम्बितमर्पय। फलद्भाग्योदये लक्ष्मी समस्तपुरवासिनी। प्रसीद मे महालक्ष्मी परिपूर्णमनोरथे। अयोध्यादिषु सर्वेषु नगरेषु समास्थिते। वैभवैर्विविधैर्युक्तैः समागच्छ मुदान्विते। समागच्छ समागच्छ ममाग्रे भव सुस्थिरा। करुणारसनिष्यन्दनेत्रद्वयविलासिनी। सन्निधस्त्व महालक्ष्मी त्वत्पाणिं मम मस्तके। करुणासुदया मां त्वम् अभिषिञ्च्य स्थिरं कुरु। सर्वराजगृहे लक्ष्मी समागच्छ बलान्विते। स्थित्वा सुपुरतो मेद्य प्रसादेन भयं कुरु। सादरं मस्तके हस्तं मम त्वं कृपयार्पय। सर्वराजगृहे लक्ष्मी त्वत्कला मयि तिष्ठतु। आद्यादि श्रीमहालक्ष्मी विष्णुवामाङ्कसंस्थिते। प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं। प्रसीद मे महालक्ष्मी सुप्रसीद महाशिवे। अचला भव सम्प्रीत्या सुस्थिरा भव मद्गृहे। यावत्तिष्ठन्ति वेदाश्च यावच्चन्द्रदिवाकरौ। यावद्विष्णुश्च यावत्त्वं तावत् कुरु कृपां मयि। चान्द्रीकला यथा शुक्ले वर्धते सा दिने दिने। तथा दया ते मय्येव वर्धतामभिवर्धतां। यथा वैकुण्ठनगरे यथा वै क्षीरसागरे। तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। योगिनां हृदये नित्यं यथा तिष्ठसि विष्णुना तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। नारायणस्य हृदये भवति यथास्ते नारायणोऽपि तव हृत्कमले यथास्ते। नारायणस्त्वमपि नित्यमुभौ तथैव तौ तिष्ठतां हृदि ममापि दयान्वितौ श्री। विज्ञानवृद्धिं हृदये कुरु श्री सौभाग्यवृद्धिं कुरु मे गृहे श्री। दयासुवृद्धिं कुरुतां मयि श्री सुवर्णवृद्धिं कुरु मे गृहे श्री। न मां त्यजेताश्रितकल्पवल्ली सद्भक्तचिन्तामणि कामधेनो। विश्वस्य मातर्भव सुप्रसन्ना गृहे कलत्रेषु च पुत्रवर्गे। आद्यादिमाये त्वमजाण्डबीजं त्वमेव साकार निराकृतिस्त्वं त्वया धृताश्चाब्जभवाण्डसङ्गाः। चित्रं चरित्रं तव देवि विष्णो ब्रह्मरुद्रादयो देवा वेदाश्चापि न शक्नुयुः। महिमानं तव स्तोतुं मन्दोऽहं शक्नुयां कथम्। अम्ब त्वदत्स वाक्यानि सूक्ता सूक्तानि यानि च तानि स्वीकुरु सर्वज्ञे दयालुत्वेन सादरं। भवतीं शरणं गत्वा कृतार्था स्युः पुरातना इति सञ्चिन्त्य मनसा त्वामहं शरणं व्रजे। अनन्ता नित्यसुखिनस्त्वद्भक्ता स्वत्परायणाः इति वेदप्रमाणादि देवि त्वां शरणं व्रजे। तव प्रतिज्ञा मद्भक्ता न नश्यन्तीत्यपि क्वचित् इति सञ्चित्य सञ्चित्य प्राणान् सन्धारयाम्यहम्। त्वदधीनस्त्वहं मातस्त्वत्कृपा मयि विद्यते। यावत् सम्पूर्णकामस्यातावद्देहि दयानिधे। क्षणमात्रन्न शक्नोमि जीवितं त्वत्कृपां विना। न जीवन्तीह जलजा जलं त्यक्त्वा जलग्रहा। यथा हि पुत्रवात्सल्या जननी प्रस्नुतस्तने वत्सं त्वरितमागत्य सम्प्रीणयति वत्सला। यदि स्यां तव पुत्रोऽहं माता त्वं यदि मामकी। दयापयोदरस्तन्यसुधाभिरभिषिञ्च मां। मृग्यो न गुणलेशोऽपि मयि दौषैकमन्दिरे। पांसूनां वृष्टिबिन्दूनां दोषाणां च न मे मतिः। पापिनामहमेवाग्र्यो दयालूनां त्वमग्रणेः। दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये। विधिनाहं न सृष्ये चेन्न स्यात् तव दयालुता। आमयो वा न सृष्येदौषधस्य वृतोदयः। कृपामदग्रजा किं ते अहं किं वा तदग्रजः। विचार्या देहि मे वित्तं तव देवि दयानिधे। माता पिता त्वं गुरुसद्गतिश्री त्वमेव सज्जीवनहेतुभूता। अन्यं न मन्ये जगदेकनाथे त्वमेक सर्वं मम देवि सत्ये। आद्यादिलक्ष्मीर्भव सुप्रसन्ना विशुद्धविज्ञानसुखैकदोग्ध्री। अज्ञानहन्त्री त्रिगुणातिरिक्ता प्रज्ञाननेत्री भव सुप्रसन्ना। अशेषवाग्जाड्यमलापहन्त्री नवं नवं स्पष्टसुवाक्प्रदायिनी। ममेह जिह्वाग्रसुरङ्गनर्तकी भव प्रसन्ना वदने च मे श्री। समस्तसम्पत्सु विराजमाना समस्ततेजश्चय भासमाना। विष्णुप्रिये त्वं भव दीप्यमाना वाग्देवता मे नयने प्रसन्ना। सर्वप्रदर्शे सकलार्थदे त्वं प्रभासुलावण्य दया प्रदोग्ध्री। सुवर्णदे त्वं सुमुखी भव श्रीर्हिरण्मयी मे नयने प्रसन्ना। सर्वार्थदा सर्वजगत्प्रसूतिः सर्वेश्वरी सर्वभयापहन्त्री। सर्वोन्नता त्वं सुमुखी भव श्रीर्हिरण्मयी मे नयने प्रसन्ना। समस्तविघ्नौघविनाशकारिणी समस्तभक्तोदरणे विचक्षणा। अनन्तसौभाग्यसुखप्रदायिनी हिरण्मयी मे नयने प्रसन्ना। देवि प्रसीद दयनीयतमाय मह्यं देवादिनाथ भव देवगणाभिवन्द्ये। मातस्तथैव भव सन्निहिता दृशोर्मे पत्या समं मम मुखे भव सुप्रसन्ना। मा वत्स भैरभयदानकरोऽर्पितस्ते मौलौ ममेति मयि दीनदयानुकम्पे। मातः समर्पय मुदा करुणाकटाक्षं। माङ्गल्यबीजमिह न सृज जन्म मातः कटाक्ष इह कामदुक्तव मनस्तु चिन्तामणिः करः सुरतरुः सदा नवनिधिस्त्वमेवेन्दिरे भवे तव दयारसो मम रसायनं चान्वहं मुखं तव कलानिधिर्विविधवाञ्छितार्थप्रदम् यथा रसस्पर्शनतो यशोऽपि सुवर्णता स्यात् कमले तथा ते कटाक्षसंस्पर्शनतो जनानां मङ्गलानामपि मङ्गलत्वम् देहीति नास्तीति वचः प्रवेशात् भीतो रमे त्वां शरणं प्रपद्ये अतः सदास्मिन् अभयप्रदा त्वं सहैव पत्या मयि सन्निधेहि। कल्पद्रुमेण मणिना सहिता सुरम्या श्रीस्ते कलामयि रसेन रसायनेन आस्तां यतो मम शिरः करदृष्टिपाद स्पृष्टा सुवर्णवपुष स्थिरजङ्मास्युः आद्यादिविष्णो स्थिरधर्मपत्नी त्वमेव पत्या मयि सन्निधेहि। आद्यादिलक्ष्मी त्वदनुग्रहेण पदे पदे मे निधिदर्शनं स्यात्। आद्यादिलक्ष्मी हृदयं पठेद्य सराज्यलक्ष्मीमचलां तनोति। महादरिद्रोऽपि भवेदनाढ्यस्तदन्वये श्रीस्थिरतां प्रयाति। यस्य स्मरणमात्रेण तुष्टा स्याद्विष्णुवल्लभा तस्याभीष्टं तदत्याशु तं पालयति पुत्रवत्। इदं रहस्यं हृदयं सर्वकामफलप्रदं जपः पञ्चसहस्रं तु पुरश्चरणमुच्यते। त्रिकालमेककालं वा नरो भक्तिसमन्वितः यः पठेत् शृणुयाद्वापि स याति परमां श्रियं। महालक्ष्मीं समुद्दिश्य निशि भार्गववासरे इदं श्रीहृदयं जप्त्वा पञ्चवारं धनी भवेत्। अनेन हृदयेनान्नं गर्भिण्या अभिमन्त्रितं ददाति तत्कुले पुत्रो जायते श्रीपति स्वयं। नरेण वा नार्या लक्ष्मी हृदयमन्त्रिते जले पीते च तद्वंशे मन्तभाग्यो न जायते। याश्विने मासि च शुक्लपक्षे रमोत्सवे सन्निहिते सुभक्त्या पठे तथैकोत्तरवारवृद्ध्या लभेत् स सौवर्णमयीं सुवृष्टिम्। य एकभक्तोऽन्वहमेकवर्षं विशुद्धति सप्ततिवारजापि समन्दभाग्योऽपि रमाकटाक्षात् भवेत् सहस्राक्षशताधिकश्री। श्रीशाङ्घ्रिभक्तिं हरिदासदास्यं प्रसन्नमन्त्रार्थदृढैकनिष्ठां गुरो स्मृतिं निर्मलबोधबुद्धिं प्रदेहि मातः परमं पदं श्री पृथ्वीपतित्वं पुरुषोत्तमत्वं विभूतिवासं विविधार्थसिद्धिं सम्पूर्णकीर्तिं बहुवर्षभोगं प्रदेहि मे लक्ष्मि पुनः पुनस्त्वं वादार्थसिद्धिं बहुलोकवश्यं वयस्थिरत्वं ललनासुभोगं पौत्रादिलब्धिं सकलार्थसिद्धिं प्रदेहि मे भार्गवि जन्म जन्मनि। सुवर्णवृद्धिं कुरु मे गृहे श्री सुधान्यवृद्धिं कुरु मे गृहे श्री कल्याणवृद्धिं कुरु मे गृहे श्री विभूतिवृद्धिं कुरु मे गृहे श्री। ध्याये लक्ष्मीं प्रहसितमुखीं कोटिबालार्कभासां विद्युत्वर्णाम्बरवरदरां भूषणाढ्यां सुशोभां बीजापूरं सरसिजयुगं बिभ्रतीं स्वर्णपात्रं भर्त्रायुक्तां मुहुरभयदां मह्यमप्यच्युतश्रीः। गुह्याति गुह्य गोप्त्री त्वं गृहाणास्मत्कृतं जपं सिद्धिर्भवतु मे देवि त्वत्प्रसादान्मयि स्थिता। इति श्री अथर्वणरहस्ये श्रीलक्ष्मीहृदयस्तोत्रं सम्पूर्णम्। श्रीगुरुभ्यो नमः। हरिः ओम्।